कलाभ्यां चोडालङ्कृतशिकलाभ्यां निजतप फलाभ्यां भक्तेषु प्रकटितफलाभ्यां भवतु मे शिवाभ्यामस्थोकत्रिभुवनशिवाभ्यां हृदि पुनः भवाभ्यामानन्दस्पुरधनुभवाभ्यां कला चूड़ा भवतुमि चूड़ाशिकलाज तप फु प्रकटित फलाभ्या शिवाभ्यामस्थोकत्रिभुवनशिवाभ्यान आनंद स्फुनुभवाभ्या ेषु प्रकटितफलाभ्यां भवतु मे शिवाभ्यामस्तोक त्रिभुवनशिवाभ्यां हृदि पुनः भवाभ्यामानन्द पुरधनभवाभ्यां न दीरियम् कलाभ्यां चूडालङ्कृतशिकलाभ्यां निजतपः फलाभ्यां भक्तेषु प्रकटितफलाभ्यां प्रपतु मे शिवाभ्यामस्थोकत्रिभुवनशिवाभ्यां हृदि पुनः भवाभ्यामानन्दपुरधनुभवाभ्यां न तिर्यम् कलाभ्यां चूडालङ्कृतशशिकलाभ्यां निज तव भक्तेषु प्रकटितफलाभ्यां भवतु मे शिवाभ्यामस्थोकत्रिभुवनशिवाभ्यां हृदि पुनः भवाभ्यामानन्दस्फुरदनुभवाभ्यां नतिरियं कलाभ्यां चूडालङ्कृतशिकलाभ्यां निजतपः फलाभ्यां भक्तेषु प्रकटितफलाभ्यां भवतु मे शिवाभ्यामस्थोक त्रिभुवनशिवा पुनः भवाभ्यामानन्दस्पुरधनुभवाभ्यां नतिरियम् कलाभ्यां चूडालङ्कृदशशिकलाभ्याम् निजतपः फलाभ्यां पलाभ्यां भक्तेषु प्रकटितफलाभ्यां भवतु मे शिवाभ्यामस्थोकत्रिभुवन निजतप फलाभ्यां भक्तेषु प्रकटितफलाभ्यां भवतु मे शिवाभ्यामस्थोकत्रिभुवनशिवाभ्यां हृदि पुनः भवाभ्यामानन्दस्पुरधनुभवाभ्यां कला चूडालङ्कृतशिकलाभ्यां निजतप फलाभ्यां भक्तेषु प्रकटितफलाभ्यां भवतु मे शिवाभ्यामस्थोकत्रिभुवनशिवाभ्यां रथि पुनः भवभ्यामानन्द स्फुरतनुभवाभ्यां नतिरियं कलाभ्यां चूडालङ्कृतशशिकलाभ्यां निजतप फलाभ्यां भक्तेषु प्रकटितफलाभ्यां भवतु मे शिवाभ्यामस्तोक त्रिभुवनशिवाभ्यां हृदि पुनः भवाभ्यामानन्दपुरधनुभवाभ्यां न दीरियम् कलाभ्यां चूडालङ्कृतशिकलाभ्यां निजतपः फलाभ्यां भक्तेषु मे शिवाभ्यामस्थोकत्रिभुवनशिवाभ्यां हृदि पुनः भवाभ्यामानन्दपुरधनुभवाभ्यां भवा न धीर्यम् कलाभ्यां चूडालङ्कृतशशिकलाभ्यां निज फलाभ्यां भक्तेषु प्रकटितफलाभ्यां भवतु मे शिवाभ्यामस्थोकत्रिभुवनशिवाभ्यां ह्रतिपुनः भवाभ्यामानन्दस्फुरदनुभवाभ्यां भवा नतिरियं कलाभ्यां चूडालङ्कृतशिकलाभ्यां निजतपः फलाभ्यां भक्तेषु प्रकटितफलाभ्यां भवतु मे शिवाभ्यामस्तोकत्रिभुवनशिवाभ्यां हृदि पुनः भवाभ्यामानन्दस्पुरधनुभवाभ्यां भवा नतिरियं कलाभ्यां चूडालङ्कृतशिकलाभ्यां निजतपः वलाभ्यां भक्तेषु प्रकटितबलाभ्यां भवतु मे शिवा फलाभ्यां भक्तेषु प्रकटितफलाभ्यां कलाभ्यां चोडालङ्कृतशिकलाभ्यां निजतप फलाभ्यां भक्तेषु प्रकटितफलाभ्यां भवतु मे शिवाभ्यामस्थोकत्रिभुवनशिवाभ्यां हृदि पुनः नन्द स्फुरदनुभवाभ्यां न्यां कलाभ्याम् निज तव फलाभ्याम् फला भक्तेषु प्रकटितफलाभ्यां भवतु मे शिवाभ्यामस्तोक त्रिभुवनशिवाभ्यां रदि पुनः भवाभ्याम् पुरधनभवाभ्यां न दीरियं कलाभ्यां चूडालङ्कृतशिकलाभ्यां निजतपः फलाभ्यां भक्तेषु प्रकटितफलाभ्यां प्रभतु मे शिवाभ्यामस्ति शिवाभ्यामस्थोकत्रिभुवनशिवाभ्यां ह्रतिपुनः भवाभ्यामानन्दस्फुरदनुभवाभ्यां भवा नतिरियम् कलाभ्यां चूडालङ्कृतशिकलाभ्यां निजतपः फलाभ्यां भक्तेषु प्रकटितफलाभ्यां भवतु मे शिवाभ्यामस्तोकत्रिभुवनशिवाभ्यां हृदि पुनः भवाभ्यामानन्दस्पुरधनुभवाभ्यां भवा नतिरियं कलाभ्यां चूडालङ्प्रदशशिकलाभ्यां निजतपः पलाभ्यां भक्तेषु प्रकटितफलाभ्यां भवतु मे शिवा

शिकलाभ्यां निज तपः फलाभ्यां भक्तेषु प्रकटितफलाभ्यां भवतु मे शिवाभ्यामस्थोकत्रिभुवनशिवाभ्यां रथि पुनः भवभ्यामा नन्द पुरधन भवाभ्यां न दीरियम् कलाभ्यां चूडालङ्कृतशिकलाभ्याम् निजतपः फलाभ्यां भक्तेषु प्रकटितफलाभ्यां प्रपतु मे शिवाभ्यामस्थोक त्रिभुवनशिवाभ्यां हृदि चूडालङ्कृतशिकलाभ्यां निज तपः फलाभ्यां भक्तेषु प्रकटितफलाभ्यां भवतु मे शिवाभ्यामस्थोकत्रिभुवनशिवाभ्याम् त्रिभुवनशिवाभ्यां हृदि पुनः भवाभ्यामानन्दस्पुरधनुभवाभ्यां नतिरियं कलाभ्यां चूडालङ्कृशशिकलाभ्यां निजतपः पलाभ्यां भक्तेषु प्रकटितफलाभ्यां भवतु मे शिवाभ्यामस्थोकत्रिभुवनशिवाभ्यां प्रति पुनः